साल्वो वैष्मी विवाहे। यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरुंस्तुत्पुरीमभ्यभाङ्क्षीत्। प्रद्युम्नस्तं निरुन्दन्निखिलयदुबडैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्दं व्यजनिजसमर सप्तविंशत्यहान्दा। साल्वः वैष्मी विवाहे। यदुबलविजितः चन्द्रचूडाद् विमानं साल्वो वैष्मी विवाहे। यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं सह मायि तु ऐ त्वयि वसति कुरून् त्वत्पुरीम् अभ्यभाङ्क्षीत्। विन्दन् सौभं समायि त्वयि वसति कुरूंस्त्वत्पुरीमभ्यभाङ्क्षीत्। प्रद्युम्नः तं निरुन्तन् निखिल यदुबडैः न्यग्रहीद उग्रवीर्यं। प्रद्युम्नस्तं निरुन्दन्निखिल यदुबडैर्न्यग्रहीदुग्रवीर्यं तस्य अमात्यं द्युमन्दं व्यजनिज समरः 27 आहान्तः। तस्यामात्यं द्युमन्दं व्यजनिज समर 27 हान्ता। तावत् त्वं रामशाले त्वरितमुपगतखण्डितप्रायसैन्यं सौभेशं तं निरुन्दा स किल गदया शार्ङ्गमभ्रंशयते। मायातादं व्यहिंसीदभि तव पुरदस्तत्त्वया वीक्षणार्धं नाज्ञायीत्याहुरेगे तदिदमवमदं व्यास एव न्यषेदीद। तावद् त्वं रामशाली त्वरितम् उपगतः त्वरितमुपगत गण्डितप्रायसैन्यं सौवेशं तं निरुन्ताः सः च किल गदया शार्ङ्गम् अभ्रंशयद् ते। तावत् त्वं रामशाले त्वरितमुपगतखण्डितप्रायसैन्यं सौवेशं तं निरुन्दा स किल गदया शार्ङ्गमभ्रंशयते। मायातादं व्यहिंसीद अभि तव पुरतः तद् त्वया अभि क्षणार्धं न अज्ञायि इति आहुः एके तद् इदम् अवमदं व्यासः एव न्यषेदीद्। मायातादं व्यहिंसीदभि तव पुरतस्तत्त्वया वीक्षणार्धं नाज्ञायीत्याहुरेगे तदिदमवमदं व्यास एव न्यषेदीद्। क्षिप्त्वा सौभं गदाचूर्णिदमुदगनिदौ मङ्क्षुसाल्वेऽपि चक्रेणोल्कृते दन्तवक्त्र प्रसभमभिपदन्नभ्यमुञ्जद्गदां ते। कौमोदक्याहदोसावभि सुहृदनिधि चैद्यवत्प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतार। क्षिप्त्वा सौभं गदाचूर्णितम् उदकनिधौ मङ्क्षु साल्वे अपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभम् अभिपदन् अभ्यमुञ्चद गदान्ते। क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मङ्क्षुसाल्वेऽपि चक्रेणोत्कृत्ते दन्तवक्त्र प्रसभमभिपदन्नभ्यमुञ्चद्गदान्ते। कौमोदक्या हतः असौ अपि सुहृदनिधिः चैद्यवद् प्रापद् ऐक्यं सर्वेषां एषः पूर्वं त्वयि धृतमनसां मोक्षणार्थः अवतारः। कौमोदक्याहतोऽसावपि सुहृदनिधि चैद्यवत् प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतार। त्वय्यायाते तजाते किल कुरु सदसि द्यूदगे संयताया क्रन्दन्त्यायाज्ञसेन्या सकरुणमहृदाश्चेलमालामनन्दाम् अन्नान्दप्राप्त सर्वां च जमुनिचकित द्रौपदी चिन्तितोद प्राप्त शाकान्नमश्नन् मुनिगणमहृदास्तृप्तिमन्दं वनान्दे। त्वयि आयाते अद जादे किल कुरु सदसि द्यूदगे संयतायाः क्रन्दन्त्याः याज्ञसेन्याः सकरुणम् अहृदाः चेलमालाम् अनन्दाम्। त्वय्यायाते तजाते किल कुरु सदसि द्यूदगे संयताया क्रन्दन्त्यायाज्ञसेन्या सकरुणमहृदा चेलमालामनन्दाम्। अन्नान्द प्राप्त सर्वांशज मुनि चकित द्रौपदी चिन्तितः अद प्राप्तः शाकान्नम् अश्नन् मुनिगणम् अहृदाः तृप्तिम् अन्तं वनान्ते। अन्नान्दप्राप्त सर्वांशज मुनिचकित द्रौपदी चिन्तितोद प्राप्त शाकान्नमश्नन् मुनिगणमहृदास्तृप्तिमन्दं वनान्दे। युद्धोद्योगेदमन्द्रे मिलति सति वृद्धः फल्गुनेन त्वमेक कौरव्ये दत्तसैन्या करिपुरमगमो दूत्यकृत्पाण्डवार्तम्। भीष्म द्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरे क्षोभयित्वा गदोभो। युद्ध उद्योगे अद युद्धोद्योगेद मन्द्रे मिलति सति वृतः फल्गुनेन त्वम् एकः युद्धोद्योगेदमन्त्रे मिलति सति वृतः फल्गुनेन त्वमेक कौरव्ये दत्तसैन्यः करिपुरम् अगमः दूत्यकृद् पाण्डवार्तम् कौरव्ये दत्तसैन्यै करिपुरमगमो दूत्यकृत्पाण्डवार्तम् भीष्म द्रोण आदि मान्ये भीष्म द्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा आगतः अभूः व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वागतो। जिष्णोस्त्वं कृष्णसूधा खलु समरमुखे बन्धुगादे दयालुं गिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वद्य कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयदा दर्शयन् विश्वरूपम्। जिष्णोः त्वं कृष्ण सूदः खलु समरमुखे बन्धुगादे दयालुं गिन्नं तं वीक्ष्य वीरं किम् इदम् अयि सखे नित्य एकः अयम् आत्मा। जिष्णोस्त्वं कृष्णसूदा खलु समरमुखे बन्धुगादे दयालुं गिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। कः वद्यः कः अत्र हन्ता तद् इह वदभियं प्रोज्य मयि अर्पित आत्मा धर्म्यं युद्धं चर इति चरेति प्रकृतिम् अनयदाः प्रकृतिमनयदा दर्शयन् विश्वरूपम्। को वद्य कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयदा दर्शयन् विश्वरूपम्। भक्तो तं सेदभीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विविन्दत्यवनिभृदयुधं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञा विजहदरिवरं धारयन् क्रोधशाली वादावन् प्राञ्जलिं तं नतशिरसमधो वीक्ष्य मोदादभागा भक्त उत्तंसे अद भक्तोत्तंसेद भीष्मे तव धरणिभर क्षेपकृत्य एक सक्ते धरणिभरक्षेपकृत्य। प्रत्यैकसक्ते नित्यं नित्यं विभिन्दति अवनिभृद् अयुधं प्राप्त साधेज पार्थे। भक्तोतं सेद भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्यवनिभृदयुधं प्राप्त साधेज पार्थे। निःशस्त्रत्वप्रतिज्ञां विजहद अरिवरं धारयन् क्रोधशाली इव आधावन् प्राञ्जलिं तं नद शिरसम् अधो वीक्ष्य मोदाद् अभागाः। निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वादावन् प्राञ्जलिं तं नदशिरसमधो वीक्ष्य मोदादभागा। युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरिदं वैष्णवास्त्रम् वक्षस्याधत्तचक्रस्थगितरविमः प्रार्थयत् सिन्धुराजम्। नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्राभिपार्थं किमिव न हि भवान् पाण्डवानामगार्षीद्। युद्धे द्रोण अस्य हस्ति स्थिररण भगदत्त ईरिदं वैष्णव अस्त्रं वक्षसि आदत्त चक्रस्थगित रवि महाः प्रार्थयद सिन्धुराजम्। युद्धे द्रोणस्य हस्ति स्थिररण भगदत्तेरिदं वैष्णवास्त्रं वक्षस्यादत्तचक्रस्थगितरविमः प्रार्थयत् सिन्धुराजम्। नाग अस्त्रे कर्णमुक्ते क्षितिम् अवनमयन् केवलं कृत्तमौलिं तत्रे तत्र अपि पार्थं किम् इव न हि भवान् पाण्डवानाम् अगार्षीद्। नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामगार्षीद्। युद्धादौ तीर्थगामी सकलु हलधरो नैमिषक्षेत्रमृच्छन् प्रत्युत्तायिसूद क्षयकृदसुदं तल्पदे कल्पयित्वा। यज्ञज्ञं बल्वलं पर्वणि परिदळयन् स्नादतीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यादपुरीं ते। युद्धादौ तीर्थगामी सह गलु हलधरः नैमिषक्षेत्रं गृच्छन् अप्रत्युत्तायि सूद क्षयकृद् अद सुदं तल्पदे कल्पयित्वा। युद्धादौ तीर्थगामी सकलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्तायि सूद क्षयकृदसुदं तल्पदे कल्पयित्वा। यज्ञज्ञं बल्वलं पर्वणि परिदळयन् स्नादतीर्थः। रणान्ते सम्प्राप्तः भीम दुर्योधनरणम् अशमं वीक्ष्य यादः पुरीं ते। यज्ञघ्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यादः पुरीं ते। संसुप्त द्रौपदेय क्षपणहदधियं द्रौणिमेत्यत्वदुक्त्या तन्मोक्तं ब्राह्ममस्त्रं समहृद विजयो मौलिरत्नं च जह्रे। उच्चित्यै पाण्डवानां पुनरभिज विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जडरमगा चक्रपाणिर्विभो त्वं। संसुप्त द्रौपदेय क्षपणहदधियं द्रौणिम् एत्य त्वदुक्त्या तन्मोक्तं ब्राह्मम् अस्त्रं समहृद विजयः मौलिरत्नं च जह्रे। संसुप्त द्रौपदेय क्षपणहदधियं द्रौणिमेत्यत्वदुक्त्या तन्मोक्तं ब्राह्ममस्त्रं समहृद विजयो मौलिरत्नं च जह्रे। उच्चित्यै पाण्डवानां पुनरभिज विशदि उत्तरा गर्भमस्त्रे रक्षन् अङ्गुष्ठमात्रः किल जडरम् अगाह चक्रपाणिः विभो त्वम्। उच्चित्यै पाण्डवानां पुनरभिज विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जडरमगा चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनोरभिदधदखिलं चन्दमृत्युः स भीष्मस्त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयम्। संयाज्यादाश्वमेधैस्त्रिभिरधिमहिदैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपदे पाहि मां सर्वरोगाद्। धर्म औगं धर्मौगं धर्मसूनोः अभिदधद् अखिलं चन्दमृत्युः सः भीष्मः त्वां पश्यन् भक्तिभूम्ना एव हे सपदि ययौ निष्कल ब्रह्मभूयम्। धर्मौघं धर्मसूनोरभिदधदखिलं चन्दमृत्युः स भीष्मस्त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयम्। संयाज्य अद अश्वमेधैः त्रिभिः अधिमहिदैः धर्मजं पूर्णकामं सम्प्राप्तः द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगाद्। संयाज्यादाश्वमेधैस्त्रिभिरधिमहिदैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपदे पाहि मां सर्वरोगात्।